श्री नवग्रह स्तोत्रम् जपाकुसुमशङ्काशं काश्यपेयं महद्युतिं तमोरिं सर्वपापगणं प्रणतोऽस्मि दिवाकरं दधिशङ्खतुषाराभं क्षीरोदार्णवसम्भवं नमामि शशिनं सोमं शम्भोर्मुकुटभूषणं धरणीगर्भसम्भूतं तं विद्युत्कान्तेः समप्रभं कुमारं शक्तिहस्तं च तं मङ्गलं प्रणमाम्यहं प्रियङ्गुकलिकाश्यामं रूपेण प्रतिमं बुधं सौम्यं सौम्यगुणोपेतं तं बुधं प्रणमाम्यहं देवानां च ऋषीणां च गुरुकाञ्चनसन्निभं बुद्धिभूतं त्रिलोकेशं तन्नमामि बृहस्पतिं हिमकृन्दमुदालाभं दैत्यानां परमं गुरुं सर्वशास्त्रप्रवक्तारं भार्गवं प्रणमाम्यहं नीलाञ्जनसमाभासं रविपुत्रं यमाग्रजं छायामार्तण्डसम्भूतं तन्नमामि शनैश्चरम् अर्धकायं महावीर्यं चन्द्रादित्यविवर्धनं सिंहिकागर्भसम्भूतं तन्राहुं प्रणमाम्यहं पलाशपुष्पशङ्काशं तारकाग्रहमस्तकं रौद्रं रौद्रात्मकं घोरं तं केतु प्रणमाम्यहम् इति व्यासमुखोद्गीतं यः पठेत् सुसमाहिता दिवा वा यदि वा रात्रो विघ्नशान्तिर्भविष्यति नरनारी नृपाणां च भवदुपसनाशना ऐश्वर्यम् अतुलं तेषाम् आरोग्यं पुष्टिवर्धनम् इति श्री महर्षि व्यास विरचित नवग्रह स्तोत्रं संपूर्णम्।